श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अथ पञ्चविंशोऽध्यायः மூன்றாவது ஸ்கந்தம் 25வது அத்தியாயம் கபிலர் தாயாருக்கு பக்தி யோக பெருமையை கூறுதல். शौनक उवाच कपिलस्तत्त्वसङ्ख्याता भगवान् आत्ममायया जातः स्वयमजः साक्षात् आत्मप्रज्ञप्तये नृणां न ह्यस्य वर्ष्मणः पुंसां वरिं नः सर्वयोगिनां विश्रुतौ श्रुतदेवस्य भूरि तृप्यन्ति मे सवः यद्यद्विदत्ते भगवान् स्वच्छन्तात्मा आत्ममायया तानि मे श्रद्दधानस्य कीर्तन्यान्यनुकीर्तय. सूत उवाच द्वैपायनसकस्त्वेवं मैत्रेयो भगवांस्तथा प्राहेदं विदुरं प्रीतः आन्वीक्षिक्यां प्रचोदितः. मैत्रेय उवाच पितरि प्रस्थितेरण्यं मातुः प्रियचिकीर्षया तस्मिन् बिन्दुसरे वासीद् भगवान् कपिलः किल तमासीनम् अकर्माणं तत्त्वमार्गाग्रदर्शनं स्वसुतं देवहूत्याः दातुः संस्मरति वचः. देवहूतिरुवाच निर्विन्नानितरां भूमन् असदिन्द्रियदर्शनात् येन सम्भाव्यमानेन प्रपन्नान्धं तमप्रभो तस्य त्वं तमसोऽन्धस्य दुष्पारस्याद्यपारगम् सच्चक्षुर्जन्मनामन्ते लब्धं मे त्वदनुग्रहात् य आद्यो भगवान् पुंसाम् ईश्वरो वै भवान् किल लोकस्य तमसान्धस्य चक्षुःसूर्यैवोदितः अत मे देव सम्मोहम् अपाक्रष्टुं त्वमर्हसि योऽवग्रहोऽहं ममेतीद्ये एतस्मिन् योजितस्त्वया तं त्वागताहं शरणं शरण्यं स्वभृत्य संसारतरोः कुटारं जिज्ञासयाहं प्रकृतेः पुरुषस्य नमामि सद्धर्मविदां वरिष्ठम्. मैत्रेय उवाच इति स्वमातुर्निरवध्यमीप्सितं निशम्य पुंसाम् अपवर्गवर्धनं धियाभिनन्द्यात्मवतां सतां गतेर्भभाष ईषत्स्मितशोभिताननः. श्रीभगवानुवाच योग आध्यात्मिकः पुंसामतो निःश्रेयसाय मे अत्यन्तोपरतिर्यत्र दुःखस्य च सुखस्य च तमिमं ते प्रवक्ष्यामि यमवोचं पुराणगे ऋषीणां श्रोतुकामानां योगं सर्वाङ्गनैपुणं चेतः कल्वस्य बन्धाय मुक्तये चात्मनो मतं गुणेषु सक्तं बन्धाय रतं वा पुंसि मुक्तये अहं ममाभिमानोत्थैः कामलोभादिभिर्मलैः वीतं यदा मनः शुद्धम् अदुःखमसुखं समं तदा पुरुष आत्मानं केवलं प्रकृतेः परं निरन्तरं स्वयं ज्योतिरनिमानमखण्डितं ज्ञानवैराग्ययुक्तेन भक्तियुक्तेन चात्मना परिपश्यत्युदासीनं प्रकृतिं च हतौजसं न युज्यमानया भक्त्या भगवत्यखिलात्मनि सदृशोऽस्ति शिवः पन्था योगिनां ब्रह्मसिद्धये प्रसङ्गमजरं पाशम् आत्मनः कवयो विदुः
स एव साधुषु कृतो मोक्षद्वारमपावृतं तितिक्षवः कारुणिकाः सुहृदः सर्वदेहिनाम् अजातशत्रवः शान्ताः साधवः साधुभूषणाः मय्यनन्येन भावेन भक्तिं कुर्वन्ति ये दृढां मत्कृते त्यक्तकर्माणस्त्यक्तस्वजनबान्धवाः मदाश्रया कथामृष्टाः शृण्वन्ति कथयन्ति च तपन्ति विविधास्तापाः नैदान्मद्गतचेतसः तये ते साधवः साध्वी सर्वसङ्गविवर्जिताः सङ्गस्तेष्वतते प्रार्थ्यः सङ्गदोषहराहिते सतां प्रसङ्गान् मम वीर्यसंविदो भवन्ति हृत्कर्णरसायणाः कथाः तज्जोषनादाश्वपवर्गमर्त्मनि श्रद्धारतिर्भक्तिरनुक्रमिष्यति भक्त्या पुमाञ्जातविराग ऐन्द्रिया दृष्टश्रुतान्मद्रचनानुचिन्तया चित्तस्य यत्तो ग्रहणे योगयुक्तो यतिष्यते रुजुभिर्योगमार्गैः असेवयायं प्रकृतेर्गुणानां ज्ञानेन वैराग्यविजृम्भितेन योगेन मय्यर्पितया च भक्त्या मां प्रत्यगात्मानमिहावरुन्धे देवहूतिरुवाच काचित्त्वय्युचिता भक्तिः कीदृशी मम गोचरा यया पदं ते निर्वाणम् अञ्जसान्वाष्णवा अहम् यो योगो भगवद्बाणो निर्वाणात्मंस्त्वयोदितः कीदृशः कति चाङ्गानि यतस्तत्त्वावबोधनम् तदेतन्मे विजानीहि यताहं मन्दधीर्हरे सुखं बुद्ध्येय दुर्बोधं योषा भवदनुग्रहात् मैत्रेय उवाच विदित्वार्तं कपिलो मातुरित्तं जातस्नेहो यत्र तन्वाभिजातः तत्त्वाम्नायं यत्प्रवदन्ति साङ्ख्यं प्रोवाच वै भक्तिविधानयोगम् श्रीभगवानुवाच देवानां गुणलिङ्गानामानुश्रविककर्मणां सत्त्व एवैकमनसो वृत्तिः स्वाभाविकी तु या अनिमित्ता भागवती भक्तिः सिद्धेर्गरीयसी जरयत्याशु या कोशं निगीर्णमनलो यथा नैकात्मतां मे स्पृहयन्ति केचित् मत्पादसेवाभिरता मदीहाः येन्योन्यतो भागवता प्रसज्य सभाजयन्ते मम पौरुषाणि पश्यन्ति ते मे रुचिराण्यम्बसन्तः प्रसन्नवक्त्रारुणलोचनानि रूपाणि दिव्यानि वरप्रदानि साकं वाचं स्पृहणीयां वदन्ति तैर्दर्शनीया वयवैरुदार विलासहासेक्षितवामसूक्तैः कृतात्मनो हृतप्राणांश्च भक्तिः अनिच्छतो मे गतिमन्वीं प्रयुङ्क्ते अथो विभूतिं मम माया विनस्ताम् ऐश्वर्यमष्टाङ्गम् अनुप्रवृत्तं श्रियं भागवतीं वा स्पृहयन्ति भद्रां परस्य मे तेष्णुवते तु लोके न कर्हि चिन्मत्पराशान्तरूपे नङ्क्ष्यन्ति नो मे निमिषो लेडिहेतिः
येषामहं प्रिय आत्मा सुतश्च सखा गुरुः सुहृदो दैवमिष्टम् इमं लोकं तथैवामुम् आत्मानम् उभयायिनम् आत्मानम् अनुये चेह ये रायः पशवो गृहाः विसृज्य सर्वान् अन्यांश्च मामेवं विश्वतो मुखम् भजन्त्यनन्यया भक्त्या तान् मृत्योरतिपारये नान्यत्र मद्भगवतः प्रधानपुरुषेश्वरात् आत्मनः सर्वभूतानां भयं तीव्रं निवर्तते मद्भयात्वातिवातोऽयं सूर्यस्तपति मद्भयात् वर्षतीन्द्रो दहत्यग्निर्मृत्युश्चरति मद्भयात् ज्ञानवैराग्ययुक्तेन भक्तियोगेन योगिनः क्षेमाय पादमूलं मे प्रविश्यन्त्यकुतो भयम् एतावानेव लोकेऽस्मिन् पुंसां निःश्रेयसोदयः तीव्रेण भक्तियोगेन मनोमय्यर्पितं स्थिरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कपिलोपाख्याने पञ्चविंशोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।